ॐ नमो भगवते वासुदेवाय। मैत्रेय उवाच। इति ते वर्णितः क्षत्तः कालाख्यः परमात्मनः महिमा वेदगर्भोऽथ यथास्राक्षीन्निबोध मे। ससर्जाग्रेन्धतामिस्रमथतामिस्रमादिकृत् महामोहं च मोहं च तमश्चाज्ञानवृत्तयः। दृष्ट्वा पापीयसीं सृष्टिन्नात्मानं बह्वमन्यत भगवद्ध्यानपूतेन मनसा न्यान्ततोऽसृजत्। सनकं च सनन्दं च सनातनमथात्मभूः सनत्कुमारं च मुनेन्निष्क्रियानोर्ध्वरेतसः। तान् बभाषे स्वभूः पुत्रान् प्रजासृजत पुत्रकाः तन्नैच्छन्मोक्षधर्माणो वासुदेवपरायणाः। सोऽवध्यातः सुतैरेवं प्रत्याख्यातानुशासनैः क्रोधं दुर्विषहं जातं नियन्तुमुपचक्रमे। धिया निगृह्यमाणोऽपि भ्रुवोर्मध्यात् प्रजापतेः सद्यो जायत तन्मन्युः कुमारो नीललोहितः। स वैरुरोददेवानां पूर्वजो भगवान् भवः। नामानि कुरु मेधातस्थानानि च जगद्गुरो इति तस्य वचः पाद्मो भगवान् परिपालयन्। अभ्यधाद्भद्रया वाचा मारोदीस्तत्करोमि ते यदरोदीः सुरश्रेष्ठसोद्वेग इव बालकः। ततस्त्वामभिधास्यन्ति नाम्ना रुद्र इति प्रजाः। हृदिन्द्रियाण्यसुर्व्योमवायुरग्निर्जलं मही सूर्यश्चन्द्रस्तपश्चैव स्थानान्यग्रे कृतानि मे। मन्युर्मनुर्महिनसो महाञ्छिवऋतध्वजः उग्ररेता भवः कालो वामदेवो धृतौ व्रतः। धीर्वृत्तिरुशनो मा च नियुत्सर्पिरिलाम्बिका। इरावती सुधा दीक्षा रुद्राण्यो रुद्रते स्त्रियः। गृहाणैतानि नामानि स्थानानि च सयोषणः। येभिः सृज प्रजा बह्वीः प्रजानामसि यत्पतिः। इत्यादिष्टः स गुरुणा भगवान् नीललोहितः। सत्त्वाकृतिस्वभावेन ससर्जात्मसमाः प्रजाः। रुद्राणां रुद्रसृष्टानां समन्ताद्ग्रसतां जगत्। निशाम्यासङ्ख्यशो यूथान् प्रजापतिरशङ्कता। अलं प्रजाभिः सृष्टाभिरीदृशेभिः सुरोत्तम। मया सह दहन्तेभिर्दिशश्चक्षुर्भिरुल्बणैः। तप आतिष्ठ भद्रन्ते सर्वभूतसुखावहम्। तपसैव यथा पूर्वं स्रष्टा विश्वमिदं भवान्। तपसैव परं ज्योतिर्भगवन्तमधोक्षजम्। सर्वभूतगुहावासमञ्जसा विन्दते पुमान्। मैत्रेय उवाच। एवमात्मभुवादिष्टः परिक्रम्य गिरां पतिं बाढमित्यमुमामन्त्य विवेश तपसेवनम्। अधाभिध्यायतः सर्गं दशपुत्राः प्रजज्ञिरे। भगवच्छक्तियुक्तस्य लोकसन्तानहेतवः। मरीचिरत्र्यङ्गिरसौ पुलस्त्यः पुलः क्रतुः। भृगुर्वसिष्ठो दक्षश्च दशमस्तत्र नारदः। उत्सङ्गान्नारदो जज्ञे दक्षोऽङ्गुष्ठात् स्वयंभुवः। प्राणाद्वसिष्ठः सञ्जातो भृगुस्त्वचिकरात् क्रतुः। पुलहो नाभितो जज्ञे पुलस्त्यः कर्णयोर्ऋषिः। अङ्गिरामुखतोक्ष्णोत्रिर्मरीचिर्मनसोऽभवत्। धर्मस्तनाद्दक्षिणतो यत्र नारायणः स्वयम्। अधर्मपृष्ठतो यस्मान्मृत्युर्लोकभयङ्करः। हृदि कामो भ्रुवः क्रोधो लोभश्चाधरदच्छदात्। आस्याद्वाक्सिन्धवो मेढ्रान्निर्ऋतिः पायोरखाश्रयः। छायायाः कर्दमो जज्ञे देवहूत्याः पतिप्रभुः। मनसो देहतश्चेदं जज्ञे विश्वकृतो जगत्। वाचन्दुहितरं तन्वीं स्वयम्भोर्हरतीं मनः। अकामाञ्चकमे क्षत्तः सकाम इति न श्रुतम्। तमधर्मे कृतमतिं विलोक्य पितरं सुताः। मरीचिमुख्यामुनयो विश्रम्भात् प्रत्यबोधयन्। नैतत्पूर्वैः कृतं त्वद्येन करिष्यन्ति चापरे। यत्त्वन्दुहितरं गच्छेरनुगृह्याङ्गजं प्रभुः। तेजीयसामपि ह्येतन्न सुश्लोक्यं जगद्गुरो। यद्वृत्तमनुतिष्ठन् वै लोकः क्षेमाय कल्पते। तस्मै नमो भगवते य इदं स्वेन रोचिषा। आत्मस्थं व्यञ्जयामास सधर्मं पातुमर्हति। स इत्थं गृणतः पुत्रान् पुरो दृष्ट्वा प्रजापतीन्। प्रजापतिपतिस्तन्वन्तत्याजव्रीडितस्तदा। तान् दिशो जगृहुर्घोरान्नीहारं यद्विदुस्तमः। कदाचिद्ध्यायतः स्रष्टुर्वेदा आसंश्चतुर्मुखात्। कथं स्रक्ष्याम्यहं लोकान् समवेतान् यथा पुरा। चातुर्होत्रं कर्मतन्त्रमुपवेदनयैः सह। धर्मस्य पादाश्चत्वारस्तथैवाश्रमवृत्तयः। विदुर उवाच। स वै विश्वसृजामीशो वेदादीन् मुखतोऽसृजत्। यद्यद्येनासृजद्देवस्तन्मे ब्रूहि तपोधन। मैत्रेय उवाच। ऋग्यजुस्सामाथर्वाख्यान् वेदान् पूर्वादिभिर्मुखैः। शस्त्रमिज्यां स्तुतिस्तोमं प्रायश्चित्तं यथात्क्रमात्। आयुर्वेदं धनुर्वेदं गान्धर्वं वेदमात्मनः। स्थापत्यं चासृजद्वेदं क्रमात् पूर्वादिभिर्मुखैः। इतिहासपुराणानि पञ्चमं वेदमीश्वरः। सर्वेभ्य एव वक्त्रेभ्यः ससृजे सर्वदर्शनः। षोडशुक्थौ पूर्ववक्त्रात् पुरीष्यग्निष्टुतावध। आप्तोर्यामातिरात्रौ च वाजपेयं सगोसवम्। विद्यादानं तपः सत्यं धर्मस्येति पदानि च। आश्रमांश्च यथासङ्ख्यमसृजत् सह वृत्तिभिः। सावित्रं प्राजापत्यं च ब्राह्मं चाथ बृहत्तथा। वार्तासञ्चयशालीनशिलोञ्छ इति वै गृहे। वैखानसा वालखिल्यौदुम्बराः फेन पावने। न्यासे कुटीचकः पूर्वं बह्वोदो हंसनिष्क्रियौ। आन्वीक्षिकी त्रयी वार्ता दण्डनीतिस्तथैव च। एवं व्याहृतयश्चासन् प्रणवो ह्यस्य दह्रतः। तस्योष्णिगासील्लोमभ्यो गायत्री च त्वचो विभोः। त्रिष्टुं मांसात् स्नुतोऽनुष्टुब्जगत्यस्थः प्रजापतेः। मज्जायाः पङ्क्तिरुत्पन्ना बृहती प्राणतोऽभवत्। स्पर्शस्तस्याभवज्जीवस्वरो देह उदाहृतः। ऊष्माणमिन्द्रियाण्याहुरन्तस्था बलमात्मनः। स्वराः सप्तविहारेण भवन्ति स्म प्रजापतेः। शब्दब्रह्मात्मनस्तस्य व्यक्ताव्यक्तात्मनः परः। ब्रह्मावभाति विततो नानाशक्त्युपबृंहितः। ततोपरामुपादाय ससर्गाय मनोदधे। ऋषीणां भूरिवीर्याणामपि सर्गमविस्तृतम्। ज्ञात्वा तद्धृदये भोजश्चिन्तयामास कौरव। अहो अद्भुतमेतन्मे व्यापृतस्यापि नित्यदा। न ह्येधन्ते प्रजानोऽनन्दैवमत्र विघातकम्। एवं युक्तकृतस्तस्य दैवं चावेक्षतस्तदा। कस्य रूपमभूद्वेधा यत्कायमभिचक्षते। ताभ्यां रूपविभागाभ्यां मिथुनं समपद्यत। यस्तु तत्र पुमान् सोऽभून्मनुस्वायम्भुवस्वराट्। स्त्रीयासीच्छतरूपाख्या महिष्यस्य महात्मनः। तदा मिथुनधर्मेण प्रजाह्येधां बभूविरे। स चापि शतरूपायां पञ्चापत्यान्यजीजनत्। प्रियव्रतोत्तानपादौ तिस्रः कन्याश्च भारत। आकूतिर्देवहूतिश्च प्रसूतिरिति सत्तमा। आकूतिं रुचजे प्रादात् कर्दमायतु मध्यमा। दक्षायादात् प्रसूतिं च यत आपूरितं जगत्। इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां तृतीयस्कन्धे द्वादशोऽध्यायः। सर्वत्र गोविन्दनामसङ्कीर्तनम्। गोविन्द गोविन्द।